श्री आञ्जनेयाष्टोत्तरशतनाम स्तोत्रम्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः, तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः, अशोकवनिकाच्छेता सर्वमायाविभञ्जनः, सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः, परविद्यापरिहार परशौर्यविनाशनः, परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः, सर्वग्रहविनाशी च भीमसेन सहायकृत्, सर्वदुःखहर सर्वलोकचारी मनोजवः, पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान्, सर्वतन्त्रस्वरूपी च सर्वयन्त्रामकस्तथा, कपीश्वरो महाकायः सर्वरोगहरः प्रभुः, बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः, कपीसेनानायकश्च भविष्यचतुराननः, कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्, सञ्चलदालसन्नद्ध लम्बमानशिखोज्ज्वलः, गन्धर्वविद्यतत्त्वज्ञो महाबलपराक्रमः, कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः, सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्, वानरः केसरीसुतः सीताशोकनिवारकः, अञ्जनागर्भसम्भूतो बालार्कसदृशाननः, विभीषणप्रियकरो दशग्रीवकुलान्तकः, लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः, चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः, अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः, लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः, गन्धमादनशैलस्थो लङ्कापुरविदाहकः, सुग्रीवसचिवो धीरः सूरो दैत्यकुलान्तकः, सुरार्चितो महातेजा रामचूडामणिप्रदः, कामरूपी पिङ्गलाक्षो वार्धिर्मैनाकपूजितः, कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः, रामसुग्रीवसन्धाता मही रावणमर्दनः, स्फटिकाभो वाघधीशो नव्याकृतिपण्डितः, चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः, सञ्जीवन्नगाहर्ता शुचिर्वाग्मी दृढव्रतः, कालनेमि प्रमथनो हरिमर्कटमर्कटः, दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहत्, योगी रामकथालोलः सीतान्वेषणपण्डितः, वज्रदण्डो वज्रनखो रुद्रवीर्यसमुद्भवः, इन्द्रजित्प्रहीतामोक् ब्रह्मास्त्रविनिवारकः, पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः, दशबाहुलोकपूज्यो जामवद्प्रीतिवर्धनः, सीतासमेत श्रीराम पादसेवाधुरन्धरः, इत्येवं श्रीहनुमतो नामा अष्टोत्तरं शतं, यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः, तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः, अशोकवनिकाच्छेता सर्वमायाविभञ्जनः, सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः, परविद्यापरिहार परशौर्यविनाशनः, परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः, सर्वग्रहविनाशी च भीमसेन सहायकृत्, सर्वदुःखहर सर्वलोकचारी मनोजवः, पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान्, सर्वतन्त्रस्वरूपी च सर्वयन्त्रामकस्तथा, कपीश्वरो महाकायः सर्वरोगहरः प्रभुः, बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः, कपीसेनानायकश्च भविष्यचतुराननः, कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्, सञ्चलदालसन्नद्ध लम्बमानशिखोज्ज्वलः, गन्धर्वविद्यतत्त्वज्ञो
महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः सूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिर्मैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता मही रावणमर्दनः स्फटिकाभो वाघधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदण्डो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित् प्रहीतामोक् ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जामवद्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नामा अष्टोत्तरं शतं यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहर सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रामकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलदालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यतत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः सूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिर्मैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता मही रावणमर्दनः स्फटिकाभो वाघधीशो नव्याकृतिपण्डितः
चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रदण्डो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित् प्रहीतामोक ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जामवद्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नामा अष्टोत्तरं शतं यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहर सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रामकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलदालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यतत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः सूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिर्मैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता मही रावणमर्दनः स्फटिकाभो वाघधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रदण्डो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित् प्रहीतामोक ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जामवद्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नामा अष्टोत्तरं शतं यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः
परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहर सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रामकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलदालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यतत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः सूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिर्मैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महीरावणमर्दनः स्फटिकाभो वाघधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदण्डो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहीतामोक् ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः दशबाहुलोकपूज्यो जामवद्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नामा अष्टोत्तरं शतं यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहर सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रामकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलदालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यतत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः
चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः सूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिर्मैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता मही रावणमर्दनः स्फटिकाभो वाघधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रदण्डो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित् प्रहीतामोक् ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जामवद्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नामा अष्टोत्तरं शतं यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहर सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रामकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलदालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यतत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः सूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिर्मैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता मही रावणमर्दनः स्फटिकाभो वाघधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रदण्डो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित् प्रहीतामोक्
ब्रह्मास्त्रवीनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जामवद्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नामा अष्टोत्तरं शतं यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहर सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रामकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलदालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यतत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः सूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिर्मैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता मही रावणमर्दनः स्फटिकाभो वाघधीशो नव्याकृतिपण्डितः चतुर्बाहुदीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदण्डो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहीतामोक ब्रह्मास्त्रवीनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जामवद्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नामा अष्टोत्तरं शतं यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहर सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रामकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व
विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलदालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यतत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः सूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिर्मैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता मही रावणमर्दनः स्फटिकाभो वाघधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदण्डो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहीतामोक् ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जामवद्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नामा अष्टोत्तरं शतम् यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहर सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रामकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलदालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यतत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः सूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः
कामरूपी पिङ्गलाक्षो वार्धिर्मैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता मही रावणमर्दनः स्फटिकाभो वाघधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदण्डो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित् प्रहीतामोक् ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जामवद्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नामा अष्टोत्तरं शतं यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहर सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रामकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलदालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यतत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिर्मैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता मही रावणमर्दनः स्फटिकाभो वाघधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदण्डो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित् प्रहीतामोक् ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोकपूज्यो जामवद्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नामा अष्टोत्तरं शतं यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात्।
इति श्री आञ्जनेय अष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।